नमो निचेरवे परिचरायारण्यानां पतये नमः स्वाहा नमस्तृगाविभ्यो जगागुंसद्भ्योमिष्टदां पतये नमः स्वाहा नमो सिमद्भ्यो रक्तञ्जरभ्य पुरुरन्तानां पतये नमः स्वाहा नमो विष्णीशिने गिरिजनाय कुलुञ्जानां पतये नमः स्वाहा नमीषुमद्भ्यो दन्वाविभ्यश्च वो नमः स्वाहा नम आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमः स्वाहा नम आयित्यद्भ्यो द्विजभ्यश्च वो नमः स्वाहा नमोऽस्यद्भ्यो विद्युद्भ्यश्च वो नमः स्वाहा नम आसीनेभ्यश्च यानेभ्यश्च वो नमः स्वाहा नमस्त्वपद्भ्यो जाग्रद्भ्यश्च वो नमः स्वाहा नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमः स्वाहा नमः सभाभ्यः सभापतिभ्यश्च वो नमः स्वाहा नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः स्वाहा नमः व्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमः स्वाहा नमः उगडाभ्यस्त्रगोमदेभ्यश्च वो नमः स्वाहा नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमः स्वाहा नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः स्वाहा नमो गणेभ्यो गणपतिभ्यश्च वो नमः स्वाहा नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः स्वाहा नमो महाभ्यः क्षुल्लकेभ्यश्च वो नमः स्वाहा नमो रथेभ्यो रथेभ्यश्च वो नमः स्वाहा नमो रथेभ्यो रथपतिभ्यश्च वो नमः स्वाहा सेनानिभ्यश्च वो नमः स्वाहा नमः क्षत्रभ्यः संग्रहेतृभ्यश्च वो नमः स्वाहा नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः स्वाहा नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः स्वाहा नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः स्वाहा नमः ईशगुरुभ्यो दन्वगुरुभ्यश्च वो नमः स्वाहा नमो मृगयभ्यश्वनेभ्यश्च वो नमः स्वाहा नमः स्वभ्यश्वपतिभ्यश्च वो नमः स्वाहा नमो भवाजित रुद्राजित स्वाहा नमः शर्राय च पशुपतये च स्वाहा नमो नीलग्रीवाय कंठाय च स्वाहा नमः कवर्धने च व्यक्तकेशाय च स्वाहा नमः सहस्राक्षाय च शतधन्वने च स्वाहा नमो गिरिशाय विष्ठाय च स्वाहा नमो मेढष्टमाय च शमदे च स्वाहा नमो ह्रस्वाय च वामनाय च स्वाहा नमो बृहते च वर्षीयसे च स्वाहा नमो वृद्धाय च संवृद्धने च स्वाहा नमो अग्र्याय च प्रथमाय च स्वाहा नमः आशवे चाजराज च स्वाहा नमः शीघ्र्याय शीभ्याय च स्वाहा नमः ऊर्व्याय च वस्वन्याय च स्वाहा नमः स्रोतस्याय दीप्याय च स्वाहा नमो ज्येष्ठाय कनिष्ठाय च स्वाहा नमः पूर्वजाय च वर्जाय च स्वाहा नमो मध्यमाय च मगल्भाय च स्वाहा नमो जघन्याय च बुद्ध्याय च स्वाहा नमः सोभ्याय वृषर्याय च स्वाहा नमो याम्याय च क्षेम्याय च स्वाहा नमः उर्वर्याय च खल्याय च स्वाहा नमः श्लोक्याय च वसान्याय च स्वाहा नमो वन्याय च कक्षाय च स्वाहा नमः श्रवाय च प्रतिश्रवाय च स्वाहा नमः आचजेनाय च आश्रिताय च स्वाहा नमः शूराय च विविन्दते च स्वाहा नमो वर्मिणे च रोदिने ध्रियाय च दप्याय च स्वाहा नमो वात्याय च रेश्म्याय च स्वाहा नमो वास्तव्याय च वास्तुमाय च स्वाहा नमः सोमाय च रुद्राय च स्वाहा नमः ताम्राय च अरुणाय च स्वाहा नमः शंगाय च पशुपतये च स्वाहा नमो उग्राय च भीमाय च स्वाहा नमो अग्रे वधाय च दूरे वधाय च स्वाहा नमो हन्त्रे च हनीयसे च स्वाहा नमो वृक्षेभ्यो हरिकेशेभ्यः स्वाहा नमः साराय स्वाहा नमः शम्भवे च मयोभवे च स्वाहा नमः शङ्कराय च महेश्वराय च स्वाहा नमः शिवाय च शिवतराय च स्वाहा नमः स्तीर्त्याय च कूर्याय च स्वाहा नमः पार्याय च मार्याय च स्वाहा नमः प्रतरणाय च उत्तरणाय च स्वाहा आर्याय च लाद्याय च स्वाहा नमः शिष्प्याय च भेन्याय च स्वाहा नमः सिगत्याय च प्रवाह्याय च स्वाहा नमः हिरण्याय च प्रपत्याय च स्वाहा नमः किगंजनाय च क्षेनाय च स्वाहा नमः कपर्दिने च पुलस्तये च स्वाहा नमो गोष्ठ्याय च गृह्याय च स्वाहा नमः स्तल्प्याय च गेह्याय च स्वाहा नमः कात्याय च वरेष्ठाय च स्वाहा नमो हृदयाय च वेश्याय च स्वाहा नमः पागुंसव्याय च स्याय च स्वाहा नमः शुष्क्याय च हरित्याय च स्वाहा नमो लोप्याय च लप्याय च स्वाहा नमः ऊर्व्याय च चूर्व्याय च स्वाहा नमः पर्ण्याय च पर्णसद्याय च स्वाहा नमो पगर्माणाय च भिक्नते च स्वाहा नमः आख्यदते च प्रख्यदते च स्वाहा नमो वक्किरिकेभ्यो देवानागो हृदयेभ्यः स्वाहा
नमो विक्षीणकेभ्यो देवानागो हृदयेभ्यः स्वाहा नमो विचिन्वत्केभ्यो देवानागो हृदयेभ्यः स्वाहा नम आनिर्हतेभ्यो देवानागो हृदयेभ्यः स्वाहा नम आमीवत्केभ्यो देवानागो हृदयेभ्यः स्वाहा द्रापे अन्धसस्पदे दरिद्रन्नीललोहिता पुरुषाणामेषां पशूनां मा भेर्मा रोमो येषां किञ्चनामव स्वाहा या ते रुद्रशिवा तनो शिवा विस्वाह भेषजी शिवा रुद्रस्य भेषजी दया नो मृदेवसे स्वाहा इमागो रुद्राय तपसे कवर्तने क्षयद्वीराय प्रवरामहे मदं यदा नस्तमधज्जपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्वनाद्रग् स्वाहा सयामानि प्रतिश्रुधि उदुत्तमं मुग्धिनो विपाशं मध्यमं श्रुता अबाधमानि जीवसे पशिष्वाहिमीयेध्यवस्त्रान्योर्जां वधे सेमन्नो अध्वरञ्याजा निनो होता परेण्यः सदाय विष्ठमन्माभिः अग्ने दिवित्माता पचाः आहिष्मासु नवे पिता पिर्यजत्यापये सखा सख्ये वरेण्यः आनो बर्हिर्षादासो वरुणो मित्रो अर्यमा सीदन्तु मनोषो यथा पूर्व्याहोतरस्य नो मन्दस्वसख्यस्या च इमा उषश्रोधी गिराः यच्चिद्धिषश्वतात्तना देवं देवं यजामहे त्वे युद्धो यते हविः प्रियो नो अस्तु विश्वतिर्होता मन्द्रो वरेण्यः प्रिया स्वग्नयो वयं स्वग्नयो हि वार्यं देवासो दधिरे च नः स्वग्नयो मनामहे अथा न उभयेषाममृतमर्त्यानां मिथः सन्तु प्रशस्तयः विश्वेभिरग्ने अग्निभिरिमं यज्ञमिदं वचाः च नोधाः सहसो योः अश्वन्नत्वा पारावन्दं वन्दध्या अग्निर्नवोभिः सम्राजन्तमध्वराणां सखानः सोनुष्यवासा पृथुप्राकाम सुषेपाः मीढ्वाम् अस्माकं बभूयात् स नो दुराच्चासाच्यनिमर्त्यादघायोः पाहि सदमिद्विश्वायुः इममोषु त्वमस्माकं सनिङ्गायत्रन्नव्यांसम् अग्ने देवेषु प्रवोचः आनो भज परमेष्वाजेषु मध्यमेषु शिक्षापस्वो अन्तामस्य विभक्तासि चित्रभानु रोर्मा ओपाक सत्यो दाशुषे क्षरसि यमग्ने पृत्सुमर्त्यमपापाजेषु यञ्जुनाः सयन्ता शश्वातीरिषाः नकीरस्य सहन्द्यवर्येता कयस्यचित् वाजो अस्ति श्रवायाः सवाजं विश्वदर्शनिरर्वद्भिरस्तु तरोता विप्रेभिरस्तु सनीता जराबोधतद्विविड्ढि विषे विषे यज्ञियाय स्तोमं रुद्राय दृशीकम् स नो महानिमानो धूमकेतुः पुरुश्चन्द्रः धिये वाजाय हिन्वतो सरेवां इव विश्वतीर्थैभ्यः केतुश्रोणोतु नः उत्थैरग्निर्बृहद्भानुः नमो महद्भ्यो नमो अर्भकेभ्यो नमो युवभ्यो नमः आशिनेभ्यः
यजामते पाञ्जति शक्नवाम माज्याया शस्यं समावृक्षिदेवाः सहनाववतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ नोरीरिषोमापराधाः येन सपत्ना अपदे भवन्विन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रादित्या उपरिस्पृशं मोग्रं चेत्तारमधिराजमक्रन् आचम्या ॐ केशवाय स्वाहा अर्चत प्रार्चत प्रियमेधासो अर्चत अर्चनोदु पुत्रका उत पुरन्न धृष्ट्वर्चत अर्चत प्रार्चत ॐ विश्वेत्ताते सवनेषु प्रवाच्याय च गर्भमघवन्निन्द्रजुन्वते पारावतै यत्पुरुषं भृतं वस्वपावृणो शरभाज ऋषिबन्धवे आचम्या ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ सङ्कर्षणाय नमः ॐ वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ मधोक्षदाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ उपेन्द्राय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे ॐ शुभाभ्यां शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे शताब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे कृष्णा गोदावर्योर्मध्यदेशे समस्तदेवता भगवद्भागवत आचार्यसन्निधौ अस्मिन् वर्तमान व्यावहारिकचान्द्रमाणेन प्रभवाषष्टिसंवत्सराणां मध्ये श्रीमत्पराभवनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे कृष्णपक्षे द्वादश्यां वासरः द्यवासरे इन्दुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायामस्यां शुभेदौ यमानस्य गोत्रोद्भवस्य जडनोळ्ळगोत्रोद्भवस्य यनुमल रेवंतरेड्डी नामधेयस्य धर्मपत्नी गीतारेड्डी नाम्न्याः कौण्डिन्यगोत्रोद्भवः सत्यनारायण रेड्डी नामधेयस्य नैमिषानाम्न्याः रियांशुनामधेयस्य आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं तेलंगाण राष्ट्र मुख्यमंत्री महाभागस्य यजमानत्वेन प्रधानार्चकेन पंडितवरेण आचार्यत्वेन समस्त ऋत्विग्वरेण्यसह अस्मिन् राष्ट्रे अनावृष्टि दुरितक्षय दुर्भिक्षदारिद्र्य दोष निवारणार्थं कृष्णवेणीसहित समस्त नदी नद तडाग कूप कूस कासार कुल्यादि जलाशयानां आनुमूलाग्रे परिपूर्ण जल समृद्ध्यर्थं काले वर्षो पर्जन्यः पृथिवी सस्यशारिणी इति आशीर्वचन सिद्ध्यर्थं पर्जन्य देवता अनुग्रह सकल सुवृष्टि धारापात वर्ष प्राप्त्यर्थं तद्वारा कर्षक कार्मिक पशुपक्ष्यादि समस्त जीवकोटि प्राणरक्षणार्थं राष्ट्रस्य सस्यश्यामल सुभिक्षा फलवाप्यर्थं समस्त प्रजानां आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं श्री यादगिरि लक्ष्मी नृसिंहस्वामी परिपूर्ण अनुग्रह कटाक्षसिद्ध्यर्थं श्री वरुण पर्जन्य इंद्र आदित्य देवता मुद्देश्य श्री जलपति वरुण देवता प्रीत्यर्थं ऋष्यशृंगी महर्षि अनुग्रह सिद्ध्यर्थं वेदोक्त वरुण सूक्त पर्जन्य सूक्त जल सूक्त अमृत पाशुपद मंत्र जप होम अर्चन पुरस्सर शास्त्रोक्त वरुण महायाग कर्म कर्मणि सकल देवता अनुग्रह प्रसादित्यर्थं वरुण याग परिपूर्णता सिद्ध्यर्थं महापूर्णाहुति होमं करिष्ये। पूर्णाहुति द्रव्य देवताभ्यो नमः। लं पृथ्वी तत्त्वात्मने पूर्णाहुत्यै नमः। गंधं परिकल्पयामि। आकाश तत्त्वात्मने पूर्णाहुत्यै नमः। पुष्पं परिकल्पयामि। यं वायुतत्त्वात्मने
పూర్ణాహుత్యై నమః ధూపమాఘ్రాపయామి రం తేజస్తత్వాత్మనే పూర్ణాహుత్యై నమః దీపం పరికల్పయామి వం అమృతతత్వాత్మనే పూర్ణాహుత్యై నమః అమృతోపహార నైవేద్యం పరికల్పయామి సంసర్వతత్వాత్మనే పూర్ణాహుత్యై నమః తాంబూలాది సర్వోపచార పూజాం సమర్పయామి అదితేను మన్యస్వ అనుమతేను మన్యస్వ సరస్వతేను మన్యస్వ దేవసవిత ప్రసువా ఓం ద్వాదశ గృహీతేన ఆజ్యేన శృచం పూరయిత్వా ఏకం ద్వే త్రీణి చత్వారి పంచ షట్ సప్త అష్టౌ నవ దశ ఏకాదశ ద్వాదశ ఇత్యాజ్యం గృహీత్వా ఓం బృహత్సామక్షత్రవృత్పురుత్తమృష్టియన్దృష్టభోజస్సుభితముగ్రవీరం ఇంద్రస్తోమేన పంచదశేన మధ్యమిదం వాతేన చకరేణ రక్షా సజ్జోజాతం ప్రపద్యామి సజ్జోజాతాయ వై నమో నమః భవే భవేనాతి భవే భవస్వమాభవోద్భవాయ నమః వామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమో రుద్రాయ నమః కాలాయ నమః కలవికరణాయ నమో బలవికరణాయ నమో బలాయ నమో బలప్రమథనాయ నమః సర్వభూతనమనాయ నమో మనోన్మనాయ నమః అఘోరేభ్యో దఘోరేభ్యో ఘోరఘోరధరేభ్యః సర్వేభ్యః సర్వసర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యః తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్ ఈశానः సర్వవిద్యానాం ఈశ్వరः సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మ శివో మే అస్తు సదా శివో ఓం సప్తతే అగ్నే సమిధః సప్త జిహ్వా సప్త ఋషయః సప్తధామ ప్రియాణి సప్తహోత్రా సప్తధాత్వా యజంతి సప్తయో ప్రణస్వా కృతేన మూర్ధానం దివో అరతిం పృథివ్యా వైశ్వానరమృతాయ జాతమగ్నిం కవిగో సమ్రాజమతిథింజనానామాసన్నా పాత్రం జనయంత దేవాః బాజా గతిమేళం బాజా ఓం యా ఫలినీర్యా ఫలా పుష్పాయాశ్చ పుష్పిణీ బృహస్పతి ప్రచోతాస్తానో ముంజన్వగో వాసః జుంబకాయ విద్మహే పాశహస్తాయ ధీమహి తన్నో వరుణః ప్రచోదయాత్ స్వాహా యజ్ఞేశ్వర భగవానికి వరుణ భగవానికి ఓం వసోర్ధారా ఘృతస్య వా ఏన మేషాధారా ముష్మిల్లోకే బిన్వమానోపతిష్ఠత ఆజ్యేన న జుహోతి తేజో వా ఆజ్యం తేజో వసోర్ధారా తేజసైవ స్మై తేజో వరుంధే లోకమమవై వసోర్ధారా కామానేవావరుంధే శంచ మే మయశ్చ మే ప్రియంచ మే ను కామశ్చ మే చౌమనసశ్చ మే భద్రంచ మే శ్రేయశ్చ మే వస్యశ్చ మే యశశ్చ మే భగశ్చ మే ద్రవిణంచ మే జంతా చ మే ధర్తా చ మే క్షేమశ్చ మే ధృతిశ్చ మే విశ్వంచ మే మహశ్చ మే సంవిక్ష మే జ్ఞాత్రంజ మే సోష్ట మే ప్రసోష్ట మే శీలంజ మే లయశ్చ మరుతంజ మే మృతంజ మే యక్ష్మంజ మే నామయచ్చ మే దీవాదుష్ట మే దీర్ఘాయుత్వంజ మే నమిత్రంజ మే భయంజ మే సుగంచ మే శయనంజ మే సూషాచ మే శిథిలంజ మే ఏకాచ మే తిస్రశ్చ మే పంచజ మే సప్తజ మే నవజ మే ఏకాదశ మే త్రయోదశ మే పంచదశ మే సప్తదశ మే నవదశ మే ఏకవింశతిష్ట మే
नो विगुंजतिष्ठ मे पंच विगुंजतिष्ठ मे सप्त विगुंजतिष्ठ मे नव विगुंजतिष्ठ मे एकत्रिगुंजतिष्ठ मे त्रयस्त्रिगुंजतिष्ठ मे ततस्रष्ट मे ष्टौत मे द्वादशत मे षोडशत मे विगुंजतिष्ठ मे चतुर्विगुंजतिष्ठ मे अष्टाविगुंजतिष्ठ मे द्वात्रिगुंजतिष्ठ मे षट्त्रिगुंजतिष्ठ मे चत्वारिगुंजतिष्ठ मे चतुश्चत्वारिगुंजतिष्ठ मे अष्टाचत्वारिगुंजतिष्ठ मे वाजश्च प्रथमश्चापिजश्च क्रतुस्तसुवस्तमूर्धा जप्यस्त्ययस्ताञ्जायनस्ताञ्जस्त भुवनस्ताधिपतिश्च स्वाहा पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति इदं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति पूर्णाहुतिमुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्यता बलसिद्धिरस्तु अदितेन्वमग्गुस्थाः अनुमतेन्वमग्गुस्थाः सरस्वतेन्वमग्गुस्थाः देवसवितः प्राचावीः ओमान्ते यज्ञेश्वराय नमः लं पृथिवी तत्त्वात्मने प्रणीता स्वप आनीय पूर्णपात्रमादाय पुनः पूरयित्वा सदसीत्यभिमन्त्रय ओम सदसि तन्मे भूया सर्वमति सर्वं मे भूया पूर्णमति पूर्णं मे भूया अक्षितमति मामे क्षेष्ठाः येन देवा पवित्रेण आत्मानं पुनते तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रमो ततोऽध्यावगं हिरण्मयमो तेन ब्रह्मविदोऽयम् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे सोमस्वस्या वरुणः समीच्या यमो राजा प्रवृणाभिपुनादमा जातवेदामोर्जयन्ते यज्ञेश्वराय नमः लं पृथिवी तत्त्वात्मने गन्धं परिकल्पयामि नमः स्वाहा ओं तत्पुरुषाद्महे महारौद्राय धीमहि तन्नो वीरभद्रः प्रचोदयात् स्वाहा वीरभद्राय इदन्नपवा पूर्वोक्ते मंगलविशिष्टायां शुभदितो श्रीगंगा भ्रमराम्बा समेता मल्लिकार्जुन स्वामी देवता मध्यस्या श्रीगंगा भ्रमराम्बा समेता मल्लिकार्जुन स्वामी देवता प्रीत्यर्थं रुद्रहवनाख्यं कर्म करिष्ये ओं मत्स्य श्री रुद्रस्वस्य अघोर ऋषिः अनुष्ठचन्दः संकर्षणमर्तस्वरूपो यो सामादित्यः परमपुरुषये रुद्रो देवता अग्निग्रमेष्ठगायागं सतरुद्रे हवरियोगः सकलस्य रुद्राद्यायस्या श्रीरुद्रो देवता एका गायत्री छन्दः त्रिस्रोनुष्टवः त्रिस्रपङ्क्तयः सप्तोनुष्टवः द्वे जगत्यौ श्रीगंगा भ्रमराम्बा समेता मल्लिकार्जुन स्वामी प्रसाद सिद्ध्यर्थे रुद्रहवरे विनियोगः अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्वमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपटबन्धात्मने नामकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः करतलकर्मुष्टाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने सरसे स्वाहा चातुर्मास्यात्मने शिखायै वषडो निरूढपटबन्धात्मने कवचाय हम ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषडो सररत्वात्मने अस्त्राय भटभोद्भवस्रोपदिग्बन्धः ध्यानम् आपादननवस्तरान्तपूर्ण ब्रह्माण्डमाविस्फुर ज्योतिस्फाटिकलिङ्गमूलबल सत्पूर्णेन्दवान्तामृतैः रुद्रादिवाकाञ्जबन्ध्याये त्रिशुद्धये द्रुपदं विप्रोपसिञ्जय शिवं ब्रह्माण्डं व्याप्तदेहा भजितमृतभासमानाभुजङ्गैः कण्ठे कालाः कपर्दाः कलितकलाश्चण्डकोदण्डहस्ताः दृक्षा रुद्राक्षबालाः सुललितबविषा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितभवानप्रयच्छन्द सौख्यम् शंभवे नमः स्वाहा ओम संजमे वयस्तमे प्रियंजमेनु कामस्तमे कामस्तमे सौमनसस्तमे भद्रंजमे श्रेयस्तमे वस्यस्तमे यशस्तमे भगस्तमे दृढंजमे अंताजमे दर्ताजमे क्षेमस्तमे दृढस्तमे विस्तंजमे भर्तमे ज्ञात्रंजमे सूस्तमे प्रसूस्तमे सिरंजमे लयस्मृतंजमे मृतंजमे क्ष्मंजमे नावेस्तमे जीवादुस्तमे दीर्घायुत्तंजमे नवित्रंजमे भयंजमे सुगंजमे सेनंजमे शोषाजमे स्वाहा ओम नमो भगवते रुद्राय नमः स्वाहा ओम नमस्ते रुद्रमन्यवतोतंशवे नमः नमस्ते स्तधन्वने बाहुभ्यामदय नमः स्वाहा याद इशस्य पदमा शिवं भभोवते ददः शिवादरव्यायादवदयानुर्द्रवर्य स्वाहा याते रुद्रशिवादनोरघोरा पापगादिनी तयानस्तनवासन्तवयागिरिशन्ताभिजागदे स्वाहा यामिशङ्गिरिशन्तहस्ते बिभरिशस्तवे शिवाङ्गिरित्रदाङ्गुरुमाहि गुंसे पुरुषञ्जगत् स्वाहा शिवेन वचसा तागिरिसाच्चावदामजे यदानः सर्वविज्जगद यक्ष्मगुं सुमनाथ स्वाहा अध्यवादिति भक्ता प्रथमो देव्यो भिषगो अहीगुश्च दर्वाङ्गं भयं सर्वास्य यदधान्य स्वाहा असंयस्ताम्रो अरुणभुत बभ्रस्व मङ्गलः ये चेमागो रुद्राभितो दक्षिस्त्रदा सहस्रसो वैशाखं हेन ये महे
स्वाहा असंयो वसर्पदनीलग्रीवो विदोगितः रूपा अदृशन्नदृशन्नदहार्यः उदयिदं विश्वाभूतानि दृष्टो मृडयाति न स्वाहा नमो अस्तनीलग्रीवाय सहस्राक्षाय मेढसे अधो ये अस्य सत्त्वानो हन्तेभ्यो कर्णमः स्वाहा प्रपञ्चतन्वनस्तुभयोरार्तियोरज्या यास्य देहस्तजपप्राता भगवो स्वाहा अवतत्यधनस्तुकं सहस्राक्षतेषुते निशीर्यशल्यानामुखा शिवो न सुवना भव स्वाहा विद्युन्दनः कपर्दिनो विशल्यो बाणवागुं उदा अनेशन्नस्येषव आभरस्य निषङ्गते स्वाहा याते हेतुर्मेडुष्टमहस्ते बभूवते यदनुः तया स्वान् विश्वदस्समयक्ष्मया पुरभज स्वाहा नमस्ते अस्तायुधायानातताय दृष्टवे उभाभ्यां तदे नमो बाहुभ्यां तव धन्वने स्वाहा परिते धन्वनो हेतिरस्मान् ऋणक्ति विश्वदः अधो यदिस्तवादे अस्मिन् ते दग्गः स्वाहा नमो हिरण्यवाहवे नान्ये दिशान्तपतये नमः स्वाहा नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः स्वाहा नमः सस्मिञ्जराय त्वषेमते बधैनां पतये नमः स्वाहा नमो बब्लुषाय व्याधिने नानां पतये नमः स्वाहा नमो हरिकेशाय उपवीतिने पुष्टानां पतये नमः स्वाहा नमो भवस्य हेत्ये जगदां पतये नमः स्वाहा नमो रुद्राय ददाविने क्षेत्राणां पतये नमः स्वाहा नमः सूताय हन्त्याय वनानां पतये नमः स्वाहा नमो रोहिताय स्तपतये वृक्षाणां पतये नमः स्वाहा नमो मन्त्रिणे वाणिजाय कक्षानां पतये नमः स्वाहा तये वारिवस्कृताय औषधीनां पतये नमः स्वाहा नमः उच्चैर्घोषाय क्रमयदेवतीनां पतये नमः स्वाहा नमः कृत्स्नवीताय दामदे सत्तनां पतये नमः स्वाहा नमः सहमानाय व्याधिनां व्याधिनीनां पतये नमः स्वाहा नमः ककुभाय निषङ्गिने सेनानां पतये नमः स्वाहा नमो निषङ्गिने सिद्धिमते तस्कराणां पतये नमः स्वाहा नमो वञ्चदे परिवञ्चदे स्थायूनां पतये नमः स्वाहा नमो निचेरवे परिचरायारण्यानां पतये नमः स्वाहा नमः स्त्रुगाविभ्यो जुगागुंसद्भ्योमिष्टदां पतये नमः स्वाहा नमो सिमद्भ्यो रक्तञ्जरभ्य पुरुदन्तानां पतये नमः स्वाहा नमः विष्णीशिने गिरिजनाय कुलुञ्जानां पतये नमः स्वाहा नमः धन्वाविभ्यश्च वो नमः स्वाहा नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमः स्वाहा नमः आयित्यभ्यो दृजभ्यश्च वो नमः स्वाहा नमोऽस्यभ्यो विद्युद्भ्यश्च वो नमः स्वाहा नमः आसीनेभ्यश्च यानेभ्यश्च वो नमः स्वाहा नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमः स्वाहा नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमः स्वाहा नमः सभाभ्यः सभापतिभ्यश्च वो नमः स्वाहा नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः स्वाहा नमः व्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमः स्वाहा नमः उगडाभ्यस्त्रगोमतीभ्यश्च वो नमः स्वाहा नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमः स्वाहा नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः स्वाहा नमो गणेभ्यो गणपतिभ्यश्च वो नमः स्वाहा नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः स्वाहा नमो महाभ्यः क्षुल्लकेभ्यश्च वो नमः स्वाहा नमो रथेभ्यो रथेभ्यश्च वो नमः स्वाहा नमो रथेभ्यो रथपतिभ्यश्च वो नमः स्वाहा सेनानिभ्यश्च वो नमः स्वाहा नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमः स्वाहा नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः स्वाहा नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः स्वाहा नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः स्वाहा नमः ईशगुरुभ्यो दण्डगुरुभ्यश्च वो नमः स्वाहा नमो मृगयभ्यश्वनिभ्यश्च वो नमः स्वाहा नमः स्वभ्यश्वपतिभ्यश्च वो नमः स्वाहा नमो भवाय रुद्राय स्वाहा नमः शर्वाय पशुपतये च स्वाहा नमो नीलग्रीवाय कंठाय च स्वाहा नमः कपर्दिने च व्यक्तकेशाय च स्वाहा नमः सहस्राक्षाय च सतधन्वने च स्वाहा नमो गिरिशाय विविष्टाय च स्वाहा नमो मेढष्टमाय चेशपदे च स्वाहा नमो ह्रस्वाय च वामनाय च स्वाहा नमो बृहते च वर्षीयसे च स्वाहा नमो वृद्धाय च संवृद्धने च स्वाहा नमो अग्र्याय च प्रथमाय च स्वाहा नमः आसवे चाजराज च स्वाहा नमः शीघ्र्याय शीभ्याय च स्वाहा नमः ऊर्व्याय च वस्वन्याय च स्वाहा नमः स्रोतस्याय
दीप्याय स्वाहा नमो ज्येष्ठादिकरिष्ठाय स्वाहा नमः पूर्वजाय च वरजाय स्वाहा नमो मध्यमाय च मगल्भाय स्वाहा नमो जघन्याय बुद्धियाय स्वाहा नमः सोभ्याय परिसर्याय स्वाहा नमो याम्याय क्षेम्याय स्वाहा नमः उर्वर्याय खल्याय स्वाहा नमः श्लोक्याय जावसान्याय स्वाहा नमो वन्याय कक्षाय स्वाहा नमः श्रवाय प्रतिश्रवाय स्वाहा नमः आजनाय जासृदाय स्वाहा नमः शूराय जावविन्दते स्वाहा नमो वर्मिणे च रोदिने स्वाहा कवचने स्वाहा नमः श्रुताय च श्रुतशेनाय स्वाहा नमो दुन्दुभ्याय चारण्याय स्वाहा नमो दृष्टवे च प्रमृजाय स्वाहा नमो दूताय प्रहिताय स्वाहा नमो निषङ्गिने च नृते स्वाहा नमस्तीक्ष्णे च वेदाजने स्वाहा नमः स्वायुद्धाय च धन्वने च स्वाहा नमः स्तुत्याय च दपत्याय च स्वाहा नमः खाट्याय च नीप्याय च स्वाहा नमः स्तुत्याय सरस्याय च स्वाहा नमो नाट्याय च वैशन्ताय च स्वाहा नमः कूप्याय च वट्याय च स्वाहा नमो वर्षाय च वर्षाय च स्वाहा नमो मेघ्याय विद्युत्याय च स्वाहा नमः ईध्र्याय च दप्याय च स्वाहा नमो वात्याय च रेश्म्याय च स्वाहा नमो वास्तव्याय च वास्तवाय च स्वाहा नमः सोमाय च रुद्राय च स्वाहा नमः ताम्राय च अरुणाय च स्वाहा नमः शङ्गाय च पशुपतये च स्वाहा नमः उग्राय च भीमाय च स्वाहा नमो अग्रे वधाय च दूरे वधाय च स्वाहा नमो हन्त्रे च हनीयसे च स्वाहा नमो वृक्षेभ्यो हरिकेशेभ्यः स्वाहा नमः साराय स्वाहा नमः शम्भवे च मयोभवे च स्वाहा नमः शङ्कराय च महेश्वराय च स्वाहा नमः शिवाय च शिवतराय च स्वाहा नमः स्तීर्याय च कूर्याय च स्वाहा नमः पार्याय च वार्याय च स्वाहा नमः प्रतरणाय च उत्तरणाय च स्वाहा हर्याय च लाद्याय च स्वाहा नमः शिष्याय च भेन्याय च स्वाहा नमः सिगत्याय च प्रवाह्याय च स्वाहा नमः हिरण्याय च प्रवत्याय च स्वाहा नमः किगंजलाय च क्षेनाय च स्वाहा नमः कपर्दिने च पुलस्तये च स्वाहा नमो गोष्ठ्याय च गृह्याय च स्वाहा नमः स्तल्प्याय च गेह्याय च स्वाहा नमः कात्याय च क्वरेष्ठाय च स्वाहा नमो हृदयाय च वेश्याय च स्वाहा नमः पागुंसव्याय च स्याय च स्वाहा नमः शिष्याय च हरित्याय च स्वाहा नमो लोप्याय च लप्याय च स्वाहा नमः ऊर्म्याय च चूर्म्याय च स्वाहा नमः पर्ण्याय च पर्णसद्याय च स्वाहा नमो पकर्माणाय च भिक्नते च स्वाहा नमः आख्यदते च प्रख्यदते च स्वाहा नमो वक्किरिकेभ्यो देवानागो हृदयेभ्यः स्वाहा नमो विक्षीणकेभ्यो देवानागो हृदयेभ्यः स्वाहा नमो विचिन्मत्केभ्यो देवानागो हृदयेभ्यः स्वाहा नमः आनिर्हतेभ्यो देवानागो हृदयेभ्यः स्वाहा नमः आमीवत्केभ्यो देवानागो हृदयेभ्यः स्वाहा द्रापे अन्धसस्पदे दरिद्रन्नीललोहिता पुरुषाणामेषां पशूनां भेर्मारोमो येषां किञ्चनामवस्वाहा याते रुद्रशिवा तनो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे दया नो मृदेवते स्वाहा इमागो रुद्राय तपसे कवर्तिने क्षयद्वीराय प्रवरामहे मदं यदा नस्तमधज्जपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मन्नात्रग्स्वाहा मृडानो रुद्रोत्तनो मेष्कृदिक्षेद्वीराय नमसा विधेमते यत्यन्त्ययोस्तुप्रदाजते पदादस्सार्द्रप्रणीतो स्वाहा मानो महान्तपदमानोर्भगं मानवक्तन्तपदमानवक्तदं मानवदेः पितरं मातरं प्रियामानस्तर्वोर्द्रेरिषस्वाहा मानस्तोकेतने मान आयुषमानो घोषमानो स्वे चुरिर्यः वीरान् मानो रुद्रभामितो वधेन विश्वन्तो नमसा विधेमते स्वाहा आरात्ये गोग्नवतपूरुषज्ञे क्षयद्वीराय स्मनमस्मेते अस्तो रक्षाचनो अथचिदेव ब्रूह्यदाचनः शर्म यच्चदबर्हा स्वाहा धर्तसदं विवानं मृगन्नाभ्यमोत्तमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्नुपददेन स्वाहा परिणो रुद्रस्य हेतुर्नक्तिपरित्वेषस्य दुर्मतिरघायोः अवस्य न भगवद्भ्यस्तनुस्वमीभ्यस्तो गायत्र्याय वृणीय स्वाहा लीढष्टवशवतमस्यवो न सुमना भव परमे वृक्ष आयुधनिधाय कृत्तिं वसान आचर विनाकं बिभ्रदागहि स्वाहा विकरद विलोकितनमस्तेऽस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मिन्नुमुन्ददा स्वाहा सहस्राणि सहस्रदा बाहुवस्तव हेतयः तासामीशानो भगवप्राचीना मुखाकृते स्वाहा सहस्राणि सहस्रसो ये रुद्रादिभूम्या
तेषागुं सहस्रयोजने धन्वानि धन्वदे स्वाहा अस्मिन् महत्तरवेऽन्तरिक्षे भवाधि तेषागुं सहस्रयोजने धन्वानि धन्वदे स्वाहा नीलग्रीवाचितिकण्ठा सर्वा दक्षवाचराः तेषागुं सहस्रयोजने धन्वानि धन्वदे स्वाहा नीलग्रीवाचितिकण्ठा देवगो रुद्रा उपश्रुताः तेषागुं सहस्रयोजने धन्वानि धन्वदे स्वाहा हे वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः सहस्रयोजने धन्वानि धन्वदे स्वाहा ये भूतानामधिपतयो विजगाचक्रवर्तिनः तेषागुं सहस्रयोजने धन्वानि धन्वदे स्वाहा ये अन्येषु विद्यन्ति पात्रेषु हितो जनानो तेषागुं सहस्रयोजने धन्वानि धन्वदे स्वाहा ये पथां पुत्रक्षीलमृता यव्यदः तेषागुं सहस्रयोजने धन्वानि धन्वदे स्वाहा ये तीर्थानि प्रचरन्ति दुर्गावन्तो निषङ्गिणः तेषागुं सहस्रयोजने धन्वानि धन्वदे स्वाहा ये एतावन्तस्य भूयागुं षट्दशो रुद्राविदस्तरे तेषागुं सहस्रयोजने धन्वानि धन्वदे स्वाहा नमो रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर् तेभ्यो नमस्ते नो मृडयन्तु देन्दिष्वायस्तु नो द्वेष्टितं भोजं भेददामि स्वाहा नमो रुद्रेभ्यो ये अन्तरिक्षे येषां मत इषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर् तेभ्यो नमस्ते नो मृडयन्तु देन्दिष्वायस्तु नो द्वेष्टितं भोजं भेददामि स्वाहा नमो रुद्रेभ्यो ये दिव्येषां वर्षविषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु देन्दिष्वायस्तु नो द्वेष्टितं भोजं भेददामि स्वाहा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षयमामृता स्वाहा यो रुद्रो अग्नम् यो अप्सयो भोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु स्वाहा एते सहस्रमयिदं वाचा मृत्यो मर्त्याय हन्तमे तान् यज्ञस्य मायजा सर्वान् विजजामहे मृत्युवे स्वाहा स्वाहा प्राणानां ग्रन्थिरसरुद्रो मा विशान्तकः तेनान्नेनाप्याय स्वाहा नमो रुद्राय विष्णवे मृत्युर्मे पाहि स्वाहा सदा शिवोम् अग्ना विष्णु सुजोषदे मावर्धन्वाङ्गिरः पुण्यैर्वाजे विरागदग्गस्वाहा वाजस्तमे प्रसवस्तमे प्रयतिस्तमे प्रतिष्ठमे धीतिस्तमे कृतस्तमे स्वरस्तमे श्लोकस्तमे श्रावस्तमे श्रुतिस्तमे ज्योतिस्तमे सुवस्तमे प्राणस्तमे पानस्तमे व्यानस्तमे सुस्तमे अदितञ्चमे वाक्चमे मनस्तमे चक्षुस्तमे श्रोत्रञ्चमे दक्षस्तमे बलञ्चम ओजस्तमे सहस्रम आयुष्चमे जनाचम आत्माचमे तनुष्चमे सर्मचमे वर्मचमे अङ्गानिचमे स्थानिचमे पुरुगुंसचमे शरीराचमे स्वाहा ज्येष्ठञ्चमाधिपत्यञ्चमे मन्यस्तमे भामस्तमे मत्समे भत्समे जयमाचमे महिमाचमे वलिमाचमे प्रतिमाचमे वृषमाचमे द्राक्षयाचमे वृद्धञ्चमे वृद्धस्तमे सत्यञ्चमे श्रद्धाचमे जगत्समे धन నెలకొల్పి